शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवे नारायणे नमोऽस्तु ते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तु ते। रोगानशेषान् पहंसु तुष्टा रुष्टा तु कामान् सकलानभीष्टा त्वामाश्रितानां विपन्नराणां त्वामाश्रिता याश्रयतां प्रयान्ति। सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरी विनाशिनम्। ॐ नमः चण्डिकायै। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री चिन्तानन्द शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ध्यानं ॐ खड्गं चक्रगदेषु चापपरिगां शूलं भुशुण्डीं शिरां शङ्खं सन्दधतीं करे त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमासपाददशकां सेवे महाकालिका यामस्तौत्सपिते हरो कमलजो हन्तुं मदं कैटभम्। ॐ नमः चण्डिकायै। ॐ ऐं मार्कण्डेयोवाच। सावर्णे सूर्यतनयो यो मनो कथितेष्टम निशामय तदुत्पत्तिं विस्तरात् मामायानुभावेन दामन्वन्तरादिव स्वभवो महाभाग सावर्णिस्तनयोरवि स्वारुचिषेन्द्रे पूर्वं चैत्रमर्षमुदव सुरतो नाम राजा समस्ते श्रीमण्डले तस्य पालित सम्यक् प्रजापुत्राणि तस्य तैर्भवति युद्धं नदीप्रबलदण्डिनं न्यूनैरपि कौलाविद्वंसि विरचितः तथा सुपरमायातो निजिदेशाधिपो भवन् आक्रान्तस्य महाभागस्तैस्तथा प्रबलारिभिः अमातेर्बलिविरतुश्चैव दुर्बलस्य दुरात्मे कोशो बलं चाप्रदं तत्रापि स्वभूरिकथा ततो मृगया व्याजेन तस्वामी स भूपति एकाग्रयमारुह्य जगामगनम्बरं सा तत्राश्रवन्द्राख्यबीजवर्यसमेतस प्रशान्ताश्रावदाकेन मुनिशिष्योपशोभितं तस्थौ कञ्चित् सकालं च मृणातेन संसदं हृदश्चेतस्य विचरन् तस्मिन् मुनिवराश्रमे सोचिन्त्यतः तद्रमद्दविषचेतन मत्पूर्वैपालितं पूर्वं मया हीनं गुरुमिदं मद्भक्तैस्तैर्सद्वृत्तिः धर्मते पालितेन वा न जाने स प्रधानो मे शूढस्ति सदा मदम् मम वैरिवशं यादाकानभोगान् लभ्यते एवमानुगता नित्यं प्रसादधनभोजने अनुवृत्तिं ध्रुवं ते नित्यं कुर्वन्त्यन्यमयि असम्यग्वशीलैस्तैः कुर्वद्भिः सतं व्ययं सञ्चितसोऽतिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्न च सत्त्वं चिन्तयामास पार्थिव तद्विप्राशमहाभ्याशे वैषम्येकं ददर्श स पृष्ठस्तेन कस्तम्भो यदुषाग्मनीन्द्रः सशुकैव कस्मात् त्वं धर्मनायैव रक्षसे इत्याकर्ण्यवचस्तस्य भूपते प्रणयोदितं प्रत्युवचनं वैश्यपश्यव्रतो नृपं वैश्यवचनमादिर्नाम वैश्यमुत्पन्नो धरणां कुले पुत्रदारिण्यस्तश्च धनुरूपादसाधुभिः विहीनश्च धनेर्दारे पुत्रीरादाय मेधनं परमभ्यागतो दुःखेन सप्ताब्धबन्धुभिः। सोऽहं न वेदि मुद्राणां कुशलाकुशलात्मकां प्रवृत्तिं सुजनानां च धारणं चातुर्संस्थिता। किं नु तेषां गृहे क्षेमम् अक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ता किं नु मे सुता। राजोवाच ये निरस्तु भवान् पुत्रदारादिभिर्धनै तेषु किं स्नेहमनुबध्नाति वैश्ववाच एवमितदा प्रावमानस्मदमज किं करोमि न बध्नाति मम निःश्रुतां मनः। ये सन्तज पितृस्नेहं धनलुब्धविनाकृत प्रतिसुजनार्थं च हरिदिष्वेमेव किमिदन्नाभिजानामि जानन्ति महामदे यत् प्रेम प्रवणं चित्तं विघ्नेषु वृन्दषु तेषां कृते मनिष्वासो जायते करोमि किं यन्न मनस्तेषु प्रीतिसुनिश्चितं। मार्कण्डेय ततस्तौ सहितो विप्रतं मुनिं समस्तं समादृणां वैश्वसौ जपादिसदमं यत्त्वा तु यदा न्यायं दानं तेन संविदम् उपविष्टवदाकर्षितकृतुर्वैश्यपादिवो। राजोवाच भगवस्त्वामहं प्रष्टुमिच्छामि मतसुतत् दुःखायन् मे मनसा स्वचित्तायतां विना मम त्वं गतराजस्य राजाङ्गेषु त्रिषुभिः जानतो विधाकसखिमेतन्मुनिसत्तमः अयं जनकृतः पुत्रे धारेभिरथोचितः स्वजने च सन्दतेषु हृदयताप्यते एवमिददाहं च बुधाविपिति दुःखितो दोषे विषेमो तविषमानसो तद्विमितन्मामर्यन्मोगिन्मनसजवतिजविकानसमर्थवशिवजनसमर्थसमर्थविषयगोचरे विशेषमामगयातिजमृतकृतदिवान्तप्रणकेचिद्रात्रमदासधापरे केचिदिवातारात्रप्रणतुलतिष्ठजनमोजसतं किं तेषां मेघभक्षणाम् मनुष्याणां तेषां राजोवाच भगवान् काय सति महामादिया भगवान् भवेति कथं न सकलमज यद्वाच सादेव तत्स्वरूपतद्वाच धर्मस्वरूपमिच्छामि देवानां कार्यसिद्ध्यर्थमाविभूति सायना उत्पन्ने लोके सान्निध्यं विधीयते योगिनां विधान विष्णु जगते करुणमेकदे आस्ते शवजकल्पान्ते भगवान् ततो सुरगुरु विज्ञातमतो वैष्णव प्रद्वद हन्त ब्रह्माण मदो सनाविकमल विष्णु ततो ब्रह्मा प्रजापति दर्शो दामोदर सुगुरु समुच रणं विश्वयो निन्द्रां तामेका देशत सुभद्रां हरि हरि देवतां विश्वदेव दादि संहारे कारणे निद्रा भगवती विष्णुतुला अंदेश प्रभु ब्रह्मवाचनं स्वाहातं सुधा स्वामी स्वात्मस्तमेश्वरी निद्रा मात्रात्मिकस्य अर्थमात्राता इत्य त्वयि तद्बालदेव महामोहाचवति मा देवी मासुरी प्रकृतिगुं सर्वसुगुणत्रये विभामिनी कालाद्रमाराद्र मोरादि धर्मत्वं श्री स्वामीश्वरी समृद्धिमुद्रिबोधनादितमशातुषितं शान्ति शान्तिरेव च खड्गनिशूलिनि घोरागतनि चक्रनाथि चापिनि मान्मुषि भगवत् सोम्य सोमद्रशि सोम्य सुन्दर पर्यावरण परमात्मा परमेश्वरेश्वरी यच्चक्षुः यत् ऋषिरुवाच भगवता ओम मदं तीर्थ विष्णु श्री महालक्ष्मी देवता श्री चंद्रसागमरी शक्ति दुर्गा बीजमजोतमजुर्वेद स्वरूप श्री महालक्ष्मी तीर्थम मध्यम चतुर्थ जपे विनियोगः। ओम अक्षस्रक्परशुं पद्मं धनुषुण्डिकां दण्डं शक्तिमसिं चरं जलजं घण्टां सुराभाजां शूलं वासुदर्शने जगति हस्ते प्रसन्नानां सेवे सैरिमर्दिनीमिमारभ्यं सरोजसां। ओम ह्रीं ऋषिर्वाचपदेवासमतित्वं पूर्णमदशतं पुरपुरैः शृणवधिपत्येवाञ्चपरिनिर्तयासुरग्रहादिवीरै देवसेन पुराजितं जितोऽसिकलां देवानिन्द्रपरमेशादुर्तदा पुराजिता देवपद्मेन प्रजापतिपुरस्कृतेषु यथा वृद्धं देवसदनुमिषादुर्शेषु अन्येषां जातिकानि समेतन्ति। सर्वे देवगणमेश्वरति यथा नमर्द्या महेन्द्रमयतमसो सर्वमरारिवचेष्टितम् शरणमवगन्नास्मोदतस्य विचिन्त्यताम् हितं निशम्य देवानां शम्भोषपुरीं ततो दिगोपपूर्णस्य वदनां ददः निश्चक्राम सौम्येन तन्योर्युगमतं शक्ति केचित् भाषा परे देवी चंडिका शूलं शताति समासुरः आदि तस्मिन् महावीरमयजमोपदाजकां गजारूढचामरश्रीदशावदनः सोऽपि चंडिका ध्यानं कालाभ्राभां शङ्खं चक्रं कृपाणं दशकं त्रिनेत्रां स्कन्धद्रुणत्रिवणमखिलं तेजसापूर्यन्ते ध्याये दुर्गां जागं तेजस्परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच शक्रादय सुरगणा नीते वीरे तस्मिन् दुरात्मनि सुरारिबले च देव्या तां दोषो प्रणदिनं रजरो गमचारुदेया दिव्यायया ददमिदं जगदात्मशक्त्या निःशेषदेव गणशक्तिसमूहमूढ्या तामम्बिकामखिलदेव महर्षिपूज्या भक्त्या नदात्मविदधातु यस्य प्रभामतुलं भगवानन्दो ब्रह्माहरशनैव तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय आशाय चाशुभभयस्य करोतु या श्री स्वयं सुकृतिनां भवनेषु लक्ष्मी पापात्मनां कृतधियां हृदयेषु पुञ्जे श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्तमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तव भूतानि सर्वेषु देवि सुरदेव गणाधिकेषु हेतु समर्थ जगदां त्रिगुणाभिदोष नाज्ञायसे हरिहरादिभिरभ्यपार सर्वाशयाखिलमिदं जगदंशभूत अव्याकृता हि परमा प्रकृतिस्त्वमाद्य यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवि पासि वै पितृगणस्य च तृप्तिहेतु रुच्चायसे त्वमत एव जनै स्वधा च या मोक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारे मोक्षादिभिर्मुनिभिरास्तसमर्थदोषैर्यासि सा भगवती परमाहि देवी शब्दात्मिका सुविमलर्घ्यजुषान्निदान रम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय पार्था च सर्वजगतां परमान्त्रिहन्नि मेधासि देवी विदधाखिल शास्त्रसारा दुर्गासि दुर्गभवसागरनौरसन्न श्रीकैटभादिकृतयैककृतादिवास गौरी त्वमेव। प्रतिष्ठा ईषत्सासममलं परिपूर्णचन्द्र बिम्बानुकालिकनगोतमकान्तिकान्त अत्यद्भुतं प्रहृतमातरुषा तथापि भक्तं विलोक्य सहसा महिषासुरेण दृष्ट्वा देवि कुपितं भ्रुकुटीकराल उद्यक्षशाङ्गसदृशक्षभियन्नसन्न प्राणान् मुमोच महिषस्तदतीव चित्तं यैर्जीव्यते कुपितान्तकदर् जनेन देवी प्रसीद परमा भवति भवाय सद्यो विनाशयसि गोपवती कुलानि जन्तु स्वस्य स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकार करुणाय सदा प्रचित्ता हेतिर्हतिर्जगदुपैति सुखं तथैति कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्य दिवं प्रयान्तु भक्तेति नूनमैतान् विनिहंसि देवि दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्र हिनोषि शस्त्रं लोकान् प्रयान्तु रिपुबोधिः शस्त्रपूता इत्थं मतिर्भवति तेष्वपि ते खड्गप्रभानिकरविस्फुरणैस्ततोग्रे शूलाग्रकान्तिनिवहेन दिशो सुराणां यन्नागता विलयमंशुमदिन्दुकण्डा योग्याननं तव विलोकयतां दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतव चिन्तमतुल्यमन्ये वीर्यं सहन्कृतदेव पराक्रमाणा वैरेष्वपि प्रकटितैव दया केनोपमा भवतु तेज पराक्रमस्य रूपं च शत्रुभयकायतिहारि क्रुद्ध चित्ते कृपा समरणे सुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन धातं त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणा भयमग्रपास्त अस्माकमुन्मदसुरारिभरां नमस्ते शूलेन पाहि देवी पाहि खड्गेन चाम्बिके घण्टासनेन पाहि च प्रजानि च राजा प्रकृति च चण्डिके रक्षितग्ने ब्राह्मणात्मशूलस्य उत्तरस्य मृदेश्वरि सौम्यानि रूपाणि त्रैलोक्ये विचरन्ति यानि च तद् घोराणि तैरक्षां स्वासदा भवं खड्गशूलगदादीनि यानि च शस्त्राणि तेऽम्बिके करपल्लवसङ्गेनि तैरस्माकं सर्वदा श्रीवाच एवस्ता श्रेष्ठेभ्ये कुसुमै नन्दनोपमयि अचिदायतां धात्री तथा भक्त्या समस्ते दशै दिव्ये धूपे धूपिता रजप्रसादमुखी प्रसादसुमुखी समस्तां प्रणतां देव्योवाच विरतां पुरुषां सर्वेरस्मद्भवाञ्जलं देवाचो भगवद्दागतं सर्वं न किञ्चित् अवशिष्यते यदन्यतस्माकं मेषासुर यदि चापि वरोधे स्वया अस्माकं मेश्वरि संस्कृता संस्कृता त्वं नो हिंसीत परमापदः यस्य मर्दस्तवेरे विष्णुं सुतिमलग्ने तस्य वित्तर्थे विवरधरधारसम्पन्नां हृदयस्मत्प्रसन्ना त्वं भवेता सर्वदाम्बिके शिल्वाच इति प्रजातिता देव जगतो देवतात्मना तथेत्युक्ता भद्रकाले भगवान् निर्दानिप इत्यर्गतं भूव सम्भूता सदा पुरा देवी देव शरीरे जगद्धरे देशनी पुरश्च गौरी समुद्भूततापत् मया दुष्कृत्यानां तथा शुम्भयोः रक्षणाय च लोकानां देवानामुपकारणे तच्छृणुस्मयाख्यानं तावत्क्रियां ते ह्रीं ॐ श्रीमार्कण्डे प्रणसावणिकमन्त्र शक्रादिस्तुतिं नाम चतुर्दश श्रीदुर्गार्पणमस्तु। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रश्रीमासदेवतां भीमाशक्ति ब्राह्मणी बीजं पुरेशदत्तं सामेत स्वरूपमासदेव उत्तरचरित्रपाठे विनियोगः उद्यानम् ॐ खण्डाशूले हरानिषङ्गमुसले चक्राधरो सायकं हस्तादे ददति गणान्तविलस शीतांशुतुल्यप्रभां गौरी देहसमोद्भवामृजगता सरस्वती मनुभजे शुम्भादिदेव्याधि। ॐ क्लीं ऋषिर्वाचा विष्णु माया नमो देवे महादेवे शिवाय सतम नमः। नमः प्रकृते वृद्धाय यदा प्रदा सदा रौद्राय नमो नित्याय गौरी धात्रे नमो नमः। ज्योत्स्नाय चन्द्ररूपिणे। पुरुषाय नमः कल्याणे वृतां हृदय सिद्धे कुर्मो नमः नैर्ते भवतां लक्ष्मी सर्वाणि नमः दुर्गाय दुर्गपादाय सारे सर्वकारिणे ख्यातदेव कृष्णाय धूम्रसं नमः अधिसौम्यादिरुद्राय तस्यै नमो नमः नमो जगत्प्रतिष्ठाय देवी नमो नमः या देवी सर्वभूतेषु विष्णुमाय सर्वदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्यते विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्था नमस्तस्यै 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 नमो नमः सर्वभूतेषु छायारूपेण संस्था नमस्तस्यै या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दया नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु तुष्टिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः इन्द्रियाणां निष्ठाद्रिभूतानां जागलेषु या भूतेषु तस्यै व्याप्तिदेवी नमो नमः चिद्रूपेण या कृत्स्नम् एतद्व्यापिसाचिकम् नमस्तस्यै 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 नमो नमः सुतासुरैः पूर्वमभीष्टशंसया तदा सुरेन्द्रेण दिनेषु सेविता करोतु सा नाम शुभे दुरीश्वरे शुभानि भद्राणि विहन्तु चापदा यासां प्रदं ज्योतिर्दैतापितैः रस्माभिरीशा च सुरे नमस्ते या च सदा तत्क्षणमेव हन्ति सा सर्वापदो भक्तिविनम्रमूर्ध्वे ऋषिर्वाच एवमस्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्यायं द्वये जानभ्यानुप्रन्दना सा प्रवीतां स्वां सुभ्रुभवद्भिस्तुते शैलकोष्ठश्चासासमद्भूता ब्रवीच्छिवः स्तोत्रमो एतद्वेदेषु मुदित्य निराकृतैः देवैः समेतैः समरिं पराजितैः शैलकोशादस्याः पार्वत्याभिषदाम्बिका कौशिकीतिमस्तेषु ततो लोकेषु गीयते तस्यां तु कृष्णवत्साभि पार्वती कालिके तस्माख्यातैमातृविदास्य ततो मिगाम्बरं रूपं विप्राणं सुमनोहर तदर्शनो मुण्डस्य वृद्धो शुभशम्भयोः काव्यानुपाय चाख्यातदेव सुमनोहरा काव्यासिद्धि महाराज भासि नैव दाते क्वचित् श्रेष्ठमति चार्वंगि देवते विदुषसा सा दृशति दाम्भवान्त सुमर्ति यानि रत्नानि वणे विदाश्वादिनि विप्रो तेन विद्वस्तानि साम्प्रतं भागदेगे कैलावदसमानितो गजतन्त्रा पुरन्द्रा पार्शातुर्जाय हृदय भुजे श्रवाय इमान हंससंयुक्तं एतदृशत्यङ्गणे रत्नबोधयायनं यदा सीवित्सोऽब्धं निधिर्ष्मा पद्मस्मानितो धनिशुरा पिञ्जयकिं तव चाब्धे मालमलाभङ्गजं छत्रपति मारुणङ्गे काञ्चनस्रवतिश्री दर्शनवरोय पुरासि प्रजापतेः वृद्धुर्गन्धा नाम शक्तिर् परिग्रहे एवं तेन रत्नानुष्ठानदानते तद्नमेषा कल्याणद्वया कस्मानिकृते ऋषिर्वाच निशम्यते वजाशुम्भा सर्वदा चण्डमुनयोः प्रेष्यामश्चूसुग्रीवदूतं देव्यमासुरम् इति चेति च वक्तव्या साकृतावसानं मम तदा चाप्यं सम्प्रीते तदा कार्यं विरलगो स तद्गतद्रासे शैलदेव शोभने सा देवी तां तदा प्राह साक्षां मधुरया गिराम् एतेवि तद्देश्वर शुम्भ त्रैलोक्य परमेश्वर दूतोऽप्रेषितस्तेन शोधकाशमिहागता अव्याताग सर्वासु यः सदा देव्युषु निजदाकिल दैत्याय सदा शृणुषुत मम त्रिलोकमिलां मम देवावशानुगा यज्ञभागिनां सर्वान् उपासनां कृतकृतम् रत्नानि मोक्षं त्वयैव रत्नं च रत्नामतिमन्द्रवाहनं शिरोद्मधुरं भूतमश्वं मामरैः उच्चैः दर्पणि पद्यरसमविदं यानि जानन् देवेषु गन्धर्वेषु स्वर्गेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतां तां देवी लोके मन्यामयं सात्मस्मानुभागचतुर्भुजवयं माममानुजं भापि निशुम्भमुर्विक्रम भजतं जला भागीरथभूता शिवयता परमेश्वरमदं प्राप्स्यते। मत्परिग्रह एतद्विद्यासमालोचन मत्परिग्रहं भज। ऋषिर्वाच इत्युक्त्वा सदा देवी गम्भीरा सुना जगौ दुर्गा भगवती भद्रा एतं धारयति जगत्। देव्युवाच सत्यमुतं रात्रं विद्या किञ्चित् त्रिलोकाधिपते शुम्भ शुम्भ च तादृश किं त्वदिपति ज्ञातं विद्या क्रियते कथं श्वेतामलबुद्धित्वा प्रतिज्ञाया कृता पुरा युवं जति संग्रामे योऽपि दर्भं यो प्रतिबलो लोके समे भर्तावशति ताकजो शुम्भोदर शुम्भ वामसुरा मां जित्वा कुञ्जणात्र पाणिभृणान्तु मे लघु धूतुवाच अवलिप्तासि मयं तं देवी व्यूहि मागता पुरा सा तं गजमे उक्तं देवेन्द्र धर्मादता ताकि स्वेन्द्र सज्ज युगं करोतु। ओम स्वस्ति मार्गणे प्रणसर्वणे मनोते देवी महात्मे देव्या दूत संवादो नाम पद्मोत्सव श्री दुर्गा प्रणमस्तु। ध्यानम् ॐ नागादेश्वरमिश्चरं मणिपनो तं सोररावले भास्वरे लता दिवाकरणे वासिनां बाला कुम्भकपालनीरजकरां चन्द्रालचूडाम्बरां सर्वाङ्गेश्वर भैरवाकनिलयां पद्मावतीं। ओम दैत्येश्वरे बलवान बल समृद्धा बलानेवसि मामेव ततो किं न करोम्यहं। ऋषिर्वाचित्वा भेदावतामस्रोतुलोचना हुङ्कारितं बलदाशकारं कृत्वा अथ कृतं मासेन वसुराणां तदा मेघवर्षकैः हे चण्ड हे मुण्ड बले भुवि परिवारितौ तद् गजत गत्वा च सामान्यतां लघु मकेशपद्वा इति शंसिविदे कृता शिषयुदे सर्वे रसुरे विनेतां तथामतां दुष्टां सिंहे च विनिपातते शिखमागतां बद्ध्वा गृहीत्वा या तामतामिकां। ॐ स्वस्ति श्री मार्गणे प्रणसावणिकवरद देवी मातृशुम्भ शुम्भसेनं धर्मलोचनमोचनां षष्ठोत्सवाद्रि दुर्गार्पणमस्तु। ध्यानम् ॐ ध्यायेयं रत्नपीठे शुककलपटितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कहलारावध्यमालां नियमितवलसच्चोलिकां रक्तवस्त्रां मातङ्गीं पादां मधुरमधमदा चित्रकोदभासि भालां। ओम ऋषिर्वाच भाग्यं खट्वांग ताडिता जगप्रकाशमसरदां गणितफलं साधयामास चक्रेश मुण्डे शब्दसूत्रसदानि जगन्निगणिजमानने श्री दुर्गार्पणमस्तु ध्यानम् ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतामयूखैरहमीत्येव विभवये भवानी। ॐ ऋषिर्वच चण्डे च ते ते मुण्डे च विनिपातिते तयोर्। युधमभूद भूयः। सर्वस्वरूपे सर्वेशे सर्वशक्ति समर्थे देवी दुर्गे देवी। धीमसि एतत्ते वदनलोचनत्रयभूषणं पातु न सर्वे देव्या कात्यायनी नमोऽस्तु ते। ज्वालाकरालमद्दुग्रमशेषसुरशूद्रं त्रिशूलं पातु नो भद्रकाली नमोऽस्तु ते। येन स्थिते तेजांसि सुरेणपुर्या जगत्सा खण्डा नो देवी वाप्युषदानि वासुरश्री वसदामजस्य रोज्ज्वलः शिवाय खड्गो भवतु चण्डिके त्वां मन्त्रमयं रोगान् शेषान् तुष्टा हृष्टा कामान् सकलान् भीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताया श्रितं प्रयन्ति। एतद्वितं यं त्वया दैवद्वेषां देवी महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं विकेतः करोति कन्या विद्यासु शास्त्रेषु विवेकदीपे स्वादेषु भाग्येषु च कातदन्या मम त्ववर्तेति महान्धकारे विभ्रमयते तदेव विश्वं रक्षांसि यत्रोग्रविषनागा यत्र रयोदस्य बलानि यत्र धवनलो यत्र तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसि ते विश्वं विश्वेश वन्द्या भवति वन्दे विश्वासयाये त्वयि भक्ति नम्रा देवी प्रसीद परिपालनो रिवीते लोकानां वरदा भव देवी वाचा वरदा भव सुरगणा वरं परमर्षित धर्मं प्रयच्छामि जगदामवकारकं सेवसुतर्वापदप्रश्नतेलोकस्य देवी वाचा देवै वसुधरे ब्रह्मशंसमे शुम्भं शुम्भ जैवान्नवसुपति मास नन्दगृहे जाता श्री दुर्गार्पणमस्तु। ध्यानम् ॐ विद्युदाम समप्रभा मृगपते स्कन्दस्थिता भूषणा कन्यामेघबालखेटविलस हस्ताभिरासेवितां हस्तैः शापं गुणान्तर्जनीं बिभ्राणामनलात्मिका शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देवी वाच हे विश्वै जमावृत्तस्तुषिते समाहितः संसकलाबाधां नाशिषं सज्जं मधुकैटं नाशं च महिषासुरघातनं ईदृशं एतदुपमदं शुंशुमयोः अष्टम्यां चतुर्दश्यां नवमं जैविकेशं रोषति जैवीय वैद्यामहं महात्मोदवन् न तेषां दुर्विदं कञ्चित् श्रुतता न चापदा भविष्यति न दारिद्र्यं न जैवीययोजनं चतुर्दनवयं दशदशतो इव राजना न शस्त्रानलयोगैर् संभविष्यति तस्मान्महात्मोदवं श्रोत्रसदा भक्त्या परं स्वस्थनमिदं उपसर्गान् शेषमाधवान् तथा धृतोत्पादमात्मशव्यं वा एतद्वृते सम्यक् नीतमाय धन्यवा बलादार्थविमोचनं सर्वधर्मिष्ठं बलिप्रदानपूजा पग्निकार्यमहोत्सवे सर्वमतचरितमुच्चं शाक्यं च जानदा जानदामभिमूलविजं धार्मिकं प्रतिशिषाम्यं प्रीतमान्यं धार्मिकं सर्वकल्याणं पूजा क्रियते च पशिवे तस्यानुमोदनं मातुं श्रुतवाक्ति स्मृतः सर्वदमिनमुददासानिता। मनुष्यपुजातेन भविष्यति न सत्य सुतमितर्मातुः पराक्रमजय भगवान् त्रिपदं यान्ति कल्याणं च वदति नन्दे जयगुलां वत्सा मानव शरणदा शान्तिगमः सर्वदा सुन्दर्शने ग्रहपीठसु रसु मानव शृणुयाम उपसर्गाणं यान्ति ग्रहपीठा दारुणा दुःस्वप्नं च निवेदिष्टं स्वस्वं जायते बालकालभूतं बालानां शान्तिकारकं शङ्कादिविधिचरणां मन्त्रिगणमोदमं दुर्वृत्तानामशेषाणां कुलाहनिकरं भूतपिशाचानां सर्ववेदनमानं वंशनिधिकारकं पशुपुष्पाणि धूपे च दगन्धिपैः दुर्पटं भजने होमे प्रोचने अन्य प्रदाने श्रेण्या प्रीतिर्मे क्रियते सास्मै सकलसुचरिते कृतमर्ति पापान् श्रुतारोगि प्रेषते कचां करोति भूदेव शरणं प्रधनम युधिष्ठिरतं यज्ञे दक्षिणं तस्मिन् कृते वैकृतं भयं सामजायते युष्माभि सुदेव यास यास परमर्षि विकृता ब्राह्मण युधा दासु प्रेषते शिवापति अरण्यप्रान्तरेव प्रतापने परिवारिता तस्य विरोधा शून्य गिरिदेवा विशत्रुभि संविवेगणयाद वमनेव वस्तुभि एकैककृतेन च कृतवन्तो आवर्धवादेन स्थितप्रतिमानवे तस्याभिषेक सुरतेन सर्वादसो रसविधान कर्तव्य तस्मै चरितं मम प्रभात सिंह पश्यतामेव तस्मै क्रमे रमावीरशेषापादालमायो एवं भगवती देवी सा नित्याभि पुनः पुनः सम्भूयकृते भूपा जगदभिपरणं तैतन्मयते विश्वं से पुरुषं सूयते साजिताजवज्ञानं दुष्टर्ति प्रेचते व्याप्तं सकलं ब्रह्माण्डमणीश्वर महाकाल्या महाकाल्या महामहेश्वरभ्य शैवकाल्या महामालेश्वरैव श्रीश्रीमतिज कृतं करोति भूतानं शैवकालसादे भावकाले सुधा सम्भोजिता पुष्पे धूपगन्धादिभिस्ता तथा देवेन्द्रपुत्रां च मतिं धर्मे गतिं शुभाम्। ॐ स्वस्ति श्री मार्कण्डेय सावर्णिके मनमन्तरे देवी महात्म्य फलश्रुतिनां दासोत्सव श्री दुर्गार्पणमस्तु। ध्यान ॐ बालार्कमण्डलाभासा चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभेदे धारयन्तीं शिवां भजे। ॐ ऋषिरुवाच एतत्कथं भूप देवी मातमोत्मयं प्रवासा देवी यद्धारते विदधते क्रियते भगवद्विष्णुमाया तया त्वमेष वैश्य चतुर्दीपानि विघ्ना मोह्यन्ते आराधना सेवना भोग स्वर्गा परदा मार्कण्डेवाच एतत् समाचार श्रुत्वा श्रुता सर्वात्मकर्णी वन्द्या मा भागवतं शिवसंस्मृतं निरुणोति गजावर्णेन च गां जगत् तपसे स च विश्वं चन्द्रशान्तमम्बायनोति गुणसन्दास च विशद भक्ति देवी सुतपरजम तौ तस्मिन् गुणे दिव्या कृत्वा मूर्ति मयमयि अरणां प्रकृतस्याः पुष्पधूपाग्निदर्पणैः निराहारो यदाहारो तन्मनस्को समाहितो आदतुस्तौ बलिं चैव निजगद्वसिरोचनं एवं समाराधयतो स्त्रीभिर्वशेदात्मनोः परिदुष्टा तथा राजनिका देव्युवाच यत्प्रति त्वया भूपत्वया च कुलग्नात्मतत्प्राप्यतां सर्वदिष्टार्थामिदत् मार्कण्डेयवाच ततो भविनिको वज्रमनुष्य जन्मनि तदेव जमराज चतुर्बलबला सोऽपि ज्ञानं अग्रणीर्वाणसा ममेत्यहमिति प्राज्ञसंस्कारकं देव्युवाच स्वल्पैरौपनिपदे स्वराज्यं भविष्यति भवान् हत्वा हरिपूर्णं तव तत्र भविष्यति मदस्य सम्प्राप्य जन्मदेवद्विष्ट सावर्णिको नाम मनुर्भवान् भवि भविष्यति वैश्यवरजत्वया यश्च बृहस्पतिवादिना त्वयं प्रयच्छसि संस्कृतं ज्ञानं भविष्यति। मार्कण्डेयवाच मनो क्लीं ओम श्री दुर्गार्पणमस्तु। ओम नमः चंडिकाय नमः चंडिकाय नमः चंडिकाय नमः चंडिकाय नमः चंडिकाय। ओम प्रथम चरित्रस्य ब्रह्मा ऋषि नागल देवता गात चंद्रनंद शक्ति रत्नका बीज तत्व स्वरूप मागल प्रथम चरित्र जपे विनियोग ध्यान। ओम गणगं जागृगदेव जापरिगां जोलं भूषणं शिराशङ्कं सन्ततिं करे त्रिणां सर्वाङ्गभूषामृतां नीलाष्टाङ्गदिमांसपादिकां सेवे महाकालिकां यामसस्पदेहलोकमनजो हन्तं पदं कैरव। ओम नमः चंडिकाय मार्कण्डेय श्रवण सूर्यधनियो मनोगतिधर्म विशामे रतुभजविश्रामकृतं वा महामन भारतराधिपाय सर्वभागसामधनियोरवे स्वारोचिषेत्रे पूर्वं त्वं स्वाहा त्वं सुधा त्वं शिखा स्वाहा त्वं मिश्रित त्रिरात मंत्र त्वं सर्व मंत्र इत्यादि त्वं देवी जननी परावत धर्म भरित सुजते जगत त्वयि भागवत देवी त्वं सर्वदा विशिष्टौ सृष्टुपादं संस्कृपाजपाणे दासुन दुरूपं जगतो जगमे च भाविता महामहामेधा स्मृति मामवाच भवति मा देवासुर भागवतं सर्वस्य गुणत्रयी भाविनी रात्रि भागवत मोहन धर्मदर्शी स्वामी ईश्वर धर्म मोति मोति देव शांति शांति जगत विष्णु घोर गत जगत शकिनी जापनी मान कृष्ण विग्रह धर्म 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 परम धर्म परम पराक्रम सेवे। ब्रह्मदेवता महावीर देव प्रजापति प्रजापति या मुक्ति हेतुरवचिन्त्य महाव्रता। सद्भिर्गुणभिरस्तसमस्तदोषे विद्यासि सा भगवती परमाहि शब्दात्मिका सुविमलदुषां विधान उद्गीतरम्यपादम् आटवतां देवी त्रयी भगवती भवभावनाय माता च सर्वजगतां परमार्तियन्त्रे शास्त्रसारा दुर्गा सुदुर्गमसागरनौनसङ्गा श्रीकैटभारहृदये कृता निवास गौरी त्वमेव शशिमौलिकृतप्रदेशा ईशसहासमबलं परिपूर्णचन्द्र बिम्बानुकारिकनगोत्तमादिकान्तम् अत्यद्भुतं प्रयत्नमातरुषाङ्गतापे पत्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितः कुपितीकराल मुच्यच्छशाङ्कसदृशच्छवियन्नसरन् प्राणां मोच महिषसरतीव चेता कैचिद्गते कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि को भवति कुलानि विज्ञातमेतत् यथास्तमेत एतं बलं सुविपुलं महिषासुरस्य ते सम्पदा जनपदेषु धनानि तेषां तेषां विशांसिरजसीदति धर्मवर्ग धन्यास एव निवृत्तात्मज भिन्नारा येषां सदा भ्युदयदा भवति प्रसन्न सर्वाणि देवि सकलानि सदैव कर्म यत्ता दुर्गा प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति जगतो भवति प्रसाद लोकत्रयेऽपि फलदानं देवी तेन दुर्गे स्मृता हरसे वेदिमशेष जन्तो स्वस्ति स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःखभयहारिणि मातुधन्या सर्वोपकारकरणाय सदा प्रचेता देवीर्हृदय जगदुपैति सुखं तथैति कुर्वन्तु नाम नरकाय चिराय पाप सङ्ग्राम मृत्युमधिगम्यतिरं प्रयान्तु मत्वेति नूनमहितां विनिहंसि देवि दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानर्षु यत्रैनोषि हस्तं लोकान् प्रयान्तु रिपुकोपि शस्त्रभूता इत्थं मतिर्भवति तेष्वपि तैः साधि खड्गप्रभानिकरविस्फुरणैर्दोगे शूलाग्रकान्तिनिमयेन दिशो सुराण धन्नागता विलयमंशुमदिन्दुखण्ड योग्यार्णं तविलोकयतां ददेन दुर्वृत्तवृत्तशमनं तव देवीशील रूपं तदैतव चिन्तमतुल्यमन्ये वीर्यं च हन्तृतदेव पराक्रम पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिगोत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रये त्रैलोक्यमेतदखिलं रिपुनाशनेन गातं त्वया समरवोदनि देवि हत्वा नीतादिवं मृगुणा भयमप्रकाश भस्माकमुन्मदसुरारिभवं नमस्ते देवी पाय खड्गे चांदगे खंडा सुवर्णा पाय चा भजन श्री चा राजा वनस्पति चा जनके रक्षिणे ब्राह्मण नाम शूल शूद्र देशो सौम्य ज्ञानी रूपान त्रैलोक्य विचरति ते यान चंद्र घोर ते रक्षा पादव खड्ग शूल दानी यान शास्त्र देवी गर्भलो संगीत ते स्पर्श बल ऋषि उवाच एव दासुर देवी कुसुमे नंदनो रचिता जगदां धात्रिता करुणे प्रहि भदा समस्त जय दिव्य धूपे धूपिता प्राप्रसाद सुमुखे स्वस्थान प्रधान सुराम देवी वाच रौद्राय नमो निताय गौरी धात्रे नमो नमः जगदुरु गणेश कल्याणप्रदान सिद्धे कर्मो नमः जयते भगवान श्री लक्ष्मी श्रवणे नमो नमः देवाय सारे सर्वगाणी शारदे कृष्णाय धूलाय नमो नमः समय रुद्राय नमो नमः नमो जगदीशाय देवे कृते नमो नमः जयते सर्व। नमः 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 नमो याते सर्वदेशे विधेय नमः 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 नमो याते सर्वदेशे बुद्धिरे पठिता नमः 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 नमो याते सर्वदेशे मित्राय पठिता नमः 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 नमो याते सर्वदेशे जुदाय पठिता नमः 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 नमो याते सर्वदेशे पठिता नमः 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 नमो याते सर्वदेशे मित्राय पठिता नमः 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 नमो याते सर्वदेशे पठिता नमः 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 नमो याते सर्वदेशे शान्ति पठिता नमः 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 नमो याते सर्वदेशे जाते पठिता नमः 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 नमो याते सर्वदेशे चर पठिता नमः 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 नमो याते सर्वदेशे शान्ति पठिता नमः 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 नमो याते सर्वदेशे शान्ति पठिता नमः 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 नमो याते सर्वदेशे सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच सांप्रतम भारतीय पारिजातरो। सर्वासु यशदा देवयोनिषु निर्जिता किल दैत्यारि सदाश्मशदात्मत्रिलोकमहिलाभवन्ति यज्ञभागानः धर्मानुपस्नामि पृथक् पृथक् त्रैलोक्यवत्तानि वंशानिषदं च हित्वा मदबलाश्रया समर्पितं यानि जातानि देवेषु अन्तरेषु पुरेषु भूतानि भूतानि तानि वै शोभने श्री सर्वादिरा सुरेन्द्राय सजविदं कुरुतं सुखसिमार्गेण प्रसावणिं देवी महादेवते समाधानं पद्मसस्य दुर्गार्पणमस्तु ॐ नागादि सर्वेषां तं सौरत्नावलि भास्वदेवतावलि वाकणिवाणि मालाकों भगवान् चन्द्राजूडां पराशरमहेश्वर भैरवं पद्मावतीं विदे ॐ Maharaj. प्रसीद विश्वेश्वरि माहि विश्व त्वामीश्वरि देवी। आधारभूता जगतस्त्वमेका त्वाहि स्वरूपेण यदस्थितासि अहं स्वरूपः दाप्यायति कृष्णमलङ्कवीर्ये त्वं कृष्णविशक्तिरनन्तवीर्या विश्वसवीर्या वर्मासि माया सम्मोहितं देवी समस्तमेतत् त्वमेव प्रसन्ना भुवि विद्या समस्ता तव देवी वेदा श्रेया समस्ता सकला जगत्सु त्रैलोक्यगुरितमभयेन काते सुदेशाभ्यपरपरोति सर्वदा देवी सर्वदानि सदा सुखे कामभन्तु सर्वस्य बुद्धिरूपेण सरस्वती सरस्वती स्वर्गप्रदे देवी नारायण नमस्ते कलाकाशादिरूपेण परिणामप्रदायि विश्वपद विश्वसुभृतं सङ्गे नारायण नमस्ते सर्वकलमाङ्गल्ये शिवे सर्वदशादिके षण्मुखे गौरी नारायण नमस्ते सृष्टि विनाशन शक्ति बुद्धि सनातनी गुणाश्रय गुणमय नारायण नमस्ते शरणागतीनाथ परित्राणपरायणे सर्वस्य देवी नारायण नमस्ते सर्वस्य युक्तिमानस्य ब्रह्माणि धारणे शोषामचर्गे देवी नारायण नमस्ते त्रिशूलचन्द्राय धरे मां माहेश्वरी स्वरूपिणे नारायण नमस्ते मयूरमुखवृत्ते महाशक्तिधरे कौमारस्थाने नारायण नमस्ते शङ्खचक्रधा शाङ्करीत ब्रह्मविदे प्रसिद्धवैष्णवी रूपे नारायण नमस्ते प्रीतोग्र महाशक्ति सरस्वती वसुन्धरे परारमण शिवे नारायण नमस्ते सिंहरूपेण उग्रदत्तमे त्रिलोकत्राण सहित नारायण नमस्ते किरीटिनि महाभजसृणोचने कृतप्राकरे चन्द्रे नारायण नमस्ते शिवदत्ते स्वरूपेण चन्द्रदत्ते महाबले घोररूपे महाकाव्ये नारायण नमस्ते नर्मदे सुरवरभूषणे चामुण्डे गुणपते नारायण नमस्ते लक्ष्मी रज महावेदे सर्वस्वरूपे सर्वदे सर्वशक्तिसमन्विते भयशयनो देवी दुर्गे देवी नमोस्तुते। हे दत्ते वदनं सौम्यां लोचने त्रिपुष्टां पादं सर्वदिव्यकास्यानि नमोस्तुते। ज्वालाकलादे देवदेश्वरं पादं प्रति सागण्डापादनो देवी पावेभ्यो जगत्सुतां असुरान्तापादं जगत्ते तस्यै कज्ज्वलधं शिवाय कटको भवन्तो शण्डके त्वां नमो रोगानशिशानपहंसे तुष्टा तुष्टा कामा सकलानभीष्टां त्वामाश्रितानां न विपन्नराणां स्वामाश्रिताया सकलां प्रयान्ति। एतत्करतं यद्गदनं त्वाद्य धर्मदेशा देवी महासुराणां रूपैरनेकेरिभूतात्ममूर्तिं कृत्वा तद् प्रकृति कन्या विद्यासु सहस्रेषु विवेकदीजे स्वादिषु भागेषु चकादोधन्या ममत्वगतेति महन्धकारे विभ्रायते तददिवं विश्वं रक्षांसयजो नागा यत्र रयोदशो बलान् यत्र दावानलो यत्र तथापि मध्ये तत्र सिद्धान्तं परिभाषे विश्वं विश्वेशयितुं परिभाषे विश्वं विश्वामिङ्गाधारयसीति विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वासयाये द्वैभक्तिनम्रा देवी प्रसीद परिपालनोर्विदे नित्यं यदा सर्वदा देव सन्ध्या पापानि सर्वजगतां प्रशमं मयासो उद्पादपाकजनतां प्रणतानां प्रसिद्धं देवी विश्वाधिकारिणी लोकवासिनी मीड्ये लोकानां वरदाभवन् देवी उवाच वरदाः करुणापरं विमृशयत तं प्रस्मृतं पश्यामि जगदात्मकारकं देवी उवाच सर्वाबाधापसं त्रिलोक्यस्काग्रेश्वरी एवमेतया कार्यसिद्धिसुनाशनम् देवी उवाच देवसुन्दरी नन्दे प्राप्ते अष्टादशतमे युगे संवीरवान् मृत्युसीमाश्रये नन्दगोपगृहे जाता यशोदा गर्भसम्भवा नारस्यामि विन्ध्या सर्वनां पुनरस्या रुद्रेण रूपेण पृथिवीतले अवतीर्यनिष्यामि वे प्रचिन्तास्नानभाव भक्त्यन्तास्नानुग्राधां रक्तदन्तापवसन्ति दाड्वेन्द्रभूपमा ततो मां देवतासुरके मधुलोके समानवा स्वन्तुपायस्यामि सुतं रक्तन्तिका भूयस्कृतानुष्ठानुमनसि मुनिश्रुतां भूमौ समस्यानुस्तां तथा सत्रेण एताणां विलक्षन्त्यां कीर्तिर्श्री मनुजा सदाक्षीं श्रीमां तथा ततो अमखिलं लोकमात्यालय सम्पदैः। यदारोग्यां त्रिलोक्ये मम बाधा करिष्यति तदाहं बाधं रूपं कृत्वा सङ्गे सर्पदं त्रैलोक्ये सहिताय वदिष्यामि महासुखम्। ब्राह्मणे च मां लोकस्ता स्तोत्रे सर्वदा इत्थं यदा यदा बाधा भूता भविष्यति तदा तदा तदावधेर्यहं करिष्यामि संशयम्। ॐ श्री मार्कण्डेय श्रावण मंत्रे देव महात्मा देवी स्तुति नाम नागरसुध्याय श्री देव्यार्पणमस्तु। विद्युद्दासमां मृगपति स्कन्धसुतां भीषणां कन्यामेकरबालखेटविलसदस्ताविरासेवितां हस्ते चक्रगदासखेटविशकां चापं गुणं तर्जनीं बिभ्राणामण्डात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देव्युवाच एभिः नित्यं स्तोस्ते समाहितः तस्याहं सकलां बाधां नाशयिष्यामि संशयम्। मधुकैटवनाशं च महिषासुरघातनं एतस्यन्ति एतद्वद्बद्धं सन्तनिसंभयोम्। अष्टम्यां चतुर्दश्यां नव्यां चैकदे सदा स्रोतस्य सेवके भक्त्या महात्मं न तेषां दुष्कृतं किञ्चित् दुष्कृतो तदा चापदा भविष्यति न दारिद्र्यं न देशस्य भोजनं तदसतो न भयं तस्य दुष्कृतो न तस्यायोगोदा काव्यादिषु तस्मान् समाध्यायां पठित्वा समाहिते श्रोतव्योदादत्य भक्त्या परं दिशाहि नरतः। उपसर्गान् देशास्तु महामारी समुद्भवान् तत्रागतमुत्तानं महात्मं समयेत्मां यत्रेत्वपट्टे संज्ञा निद्यमानि मां सतातामृते भोक्षामि नासन्तते विरुद्धं बलिवाप्रदानं पूजयामि कायते महोत्सवे सर्वदासमादुजानदासनाच जान्ता जान्ता पापे पालिपूजाकृतं मनुष्याद्वारा तत्काले महापूजा गतेस्या वर्षमे तस्यां सत्त्वा भक्तिसमृद्धा सर्वाबाधा विमुक्तो दन्दान्य सुतान् मनुष्यो मत्प्रसादेन भविष्यति न संशयः। श्रुत्वा ममेतन्मात्म्यन्ता स्वभावराक्रमोद्देशो जायते भगवान् रिपुव संशयं यान्ति कल्याणं च उपपद्यते न तेज ब्रह्मंसामात्मा पुरुषतां शान्तिकरणाय सर्वत्र सर्वसंतोषनिग्रह पीडा सदा महात्मा भवान् उपसर्गास्मै यान्ति गणपीडा सदा धातुदर्शनं सुसुप्नोपजायते बालग्राम भूतानां बालानां शान्तिकारकं संघातवेदे नृणां वेदीकृणात्मं दुर्वतानां देशानां प्रधाने परमरक्षितां भूतानां सर्वं ममेन्द्रहारमाद्यं मम सन्धिकारकं पशुपुष्टात्मोदस्य गन्धीपेशे उत्तमं विप्राणां भोजयमे पोषणीनायदर्शनम् अन्ये सर्वे भोगे प्रधाने माते तस्मिन् सते सर्वे स्वतं भर्तृपापानि तथा आरोग्यं प्रेक्षति रक्षं रोगदेवे भ्रमणाकृतं वा यदे जगतं धर्मे दर्शयितं दर्शयितं वयं पुंसां यस्याविष्टयो याश्च यास्विजाया कृता ब्राह्मणासु कृत्यात् प्रियञ्चेत् सुमामधिम् अरण्ये प्रान्तरे पापे दावाग्निपरिवारदा दावे समृद्धातो शून्ये गतो पापशत्रुभिः सिंहाभ्यागमयातो बाणिपरिपामस्तभिः राज्ञा कृतेन चापे पद्यादिबन्धको आगुणभावादेन बोधे महाकविः पौरुषादिशत्रेषु संग्रामेषु आदुभिः सर्वाबाधासु घोरेषु वीणादितवागमभां स्मृतरे चरितं रसो मुश्चन्द सन्तयात् मम प्रभात चिन्तादेव सम्भोषे भैरसा दूर्वाले पर्यन्ते स्मरन्ति चरन्ति समम ऋषुवाचः इत्युक्ता स भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान् देवारातङ्गा स्वाधिकाराणि तापदां यज्ञभाग्य सर्वे चक्रोऽग्निनादाय निरासदेव्या नेते शम्भुनि देवो युधा जगद्विवादे चस्मिन् महोग्रे विक्रमै निसंवेदनो महावीर्ये शेषापालयमायधा एवं भगवती देवी सान्निध्याय पुनः पुनः संभूय भूय जगदपरिपालयं तन्वे नमोति विश्वं सेव विश्वं प्रदूयते सा यास्तासा विज्ञातुष्टां सिद्धिं गच्छति व्यापं ते तस्करं ब्रह्माण्डं महेश्वरं महाकाले महाकाले महामारी स्वरूपया सेवकाले महामारी सेवसृष्टिर्वैद्या स्तुति करोति भूतानां सेवकाले सनातनी भवकाले नृणां सेव लक्ष्मी वृद्धि प्रदागणे सेवा भावेन लक्ष्मी विनाशाय जायते सुदासनपूज्या पुष्पधूपगन्धा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभां। ॐ श्रीमार्कण्डेय श्रावण मंत्र देवी महात्मने फलश्रुतिनाम द्वादशाध्याय श्री देव्यार्पणमस्तु। ॐ बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशबलाभिर्धारयन्तीं शिवां भजे। ॐ। भविष्यन्ति चापदे तामुपेह महाराज शरणं परमेश्वरीम् आराधिता सेवनां भोगस्वरूपापवर्गदा। मार्गण्डेवाच इति तस्य वचः श्रुत्वा श्रुतराधिपः प्रणिपत्य महाभागं संसंस्कृतं निर्भिन्नोतिमवत्वेन राज्यापहरणेन च जगामसद्यस्ते स दस्यु महामुनि सन्दर्शनात् मम्बाय नदीपुलेन संस्थिता स च वस्तोपे देवी सूक्तं परं तपं तौ तस्मिन् पुलिने देव्या कृत्वा मूर्तिमयीमयम् अर्हा च मृतस्य पशुपदूपानिर्गणे निराहारो यदाहारो तस्मिन् समाहितो ततस्तौ फलितं चैव निजागात्रागतस्थितम् एवं समाराध्यो जीवेरेषितात्मन् परितुष्टा जगद्धात्री प्रत्यक्षं प्रावचन्द्रिका देव्योवाच यत्प्रार्थे त्वया भूपा त्वया च कुलनन्दन मत्तस्पदा प्राप्तं तत्सर्वं प्रतुष्टा ददाति तद्। मार्कण्डेयोवाच ततोपप्रेन्द्रपौराज संन्यजन्मनि अत्रैव च नित्यं राजं हतसत्कुलं प्राग सोऽपि वैशतो ज्ञानं भक्ते निर्वणमानसा ममेत्यमिति प्राज्ञ सङ्गमिच्युतकारकं देव्योवाच स्वल्पैरहो निर्वृत्तैः स्वर्गाज्यो प्राप्स्यते भवान् हत्तारपूर्णकलेशं तत्र भविष्यति मृतस्य भूय सम्प्राप्य जन्मदेवादुवस्तः सावर्णिको नाम मनुर्भावो भविष्यति। वैश्वर्यतयायश्च भरोसत्तो विवाञ्छितः तं प्रयच्छामि संसिद्धे तव ज्ञानं भविष्यति। मार्कण्डेयोवाच इति दत्त्वादयो देवी यथा विलक्षणं बभूवान्तरेता सद्यो भक्त्या ताभ्याविशिष्टुता एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियर्षभ सूर्या जन्म समासाद्य सावर्णे निवता मनु। एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियर्षभ सूर्या जन्म समासाद्य सावर्णे विवता मनु। क्लीं ॐ श्री मार्कण्डेय प्राणे सावर्णि मन्वन्ते देवी महात्म्य श्रुतः वेशयोर्प्रदानं नाम त्रयोदशोऽध्याय श्रीदेव्यार्पणमस्तु। नमः शनिगाय नमः शनिगाय नमः शनिगाय ओम नमः शनिगाय नमः शनिगाय नमः शनिगाय नमः शनिगाय ओम नमः शनिगाय नमः शनिगाय नमः शनिगाय नमः शनिगाय ओम नमः शनिगाय नमः शनिगाय। ओम महिमगुष्टाभ्यां नरेन्द्रजनेभ्यां क्लीं मध्यमावनां ओम चामुण्डनागां इष्टाभ्यां हृदयादिन्यासः ओम ऐं हृदयाय नमः ह्रीं शिरसे स्वाहा क्लीं श्रीं चामुण्डाय कवचाभिषेक चामुण्डाय च स्थापनम् नमः शिखाय ओम क्लीं नमः दक्षिणे क्लीं नमः नेत्रं जाग्नः दक्षिणे मुख नमः कर्णे ब्रह्मजन च वडयं नमः नसुडे ओम क्लीं नमः गोये। ओम ऐं प्राच्यै नमः अग्नये नमः दक्षिणाय नमः नर्दे नमः क्लीं प्रतीच्यै नमः क्लीं वायवे नमः चामुण्डे नमः रमणेश्वरे नमः चामुण्डे वृद्धाय नमः चामुण्डे भूम्यै नमः खड्गं जागृगणे सुजापपरिघा शूलमुशूलिं शिरा सङ्घां सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मकुदिवासबालरसका सेवे महाकालिका या मातौ स्वपिते कमलजो तं मधुं कैटभम् आशासकरशुङ्गदेशु कुलिशं पद्मादनोष्कण्डिका दण्डां शक्तिमसिं च चर्मगलजं घण्टां सुराभाजनं शूलपाशसुदर्शने च दधति हस्ते प्रसन्नाननां सेवे शूलराणि शङ्खमुसले चक्रं धनुस्सायकं हस्ताये दधतीं घनान्तविलसत् शीतांशुदुर्। ನಿಮ್ಮನು ಭಜೆ ಶುಂಭಾದಿ ದೈತ್ಯಾದಿನಿ ಶುಂಭಾದಿ ದೈತ್ಯಾದಿನಿ ಓಂ ಐಂ ಲಕ್ಷ್ಮಾನಿಕಾಯೈ ನಮಃ ओम बाले महामाये सर्वशक्ति स्वरूपिणे चतुर्वर्ग सुई स्तन में सदा भव।